भगवती प्रातः स्मरणा चण्डीपाठ। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्ररतनवमकरकुण्डलमहारभूषामं दिव्यायुधोर्जितसुनीलशस्त्रहस्तां रक्तोऽम्बलाभचरणां भवन्ती परेशामं नमो देव्यै नमः। प्रातः नमामि महिषासुरचण्डमुण्डा सोम्भासुरप्रमुखदैत्यविनाशदक्षं ब्रह्मेन्द्रमुनिमोहनं शीललीलामं चण्डी समस्तासुरमूर्तिमनेकरूपामं नमो देव्यै नमः। प्रातः भजामि भजतामभिलाषदात्रीं धात्रीं समस्तजगतामधुरित्रापहित्रं संसारबन्धनं विमोचनमहेतुभूतामं मायां परां समधिगम्य परस्य विष्णोः नमो देव्यै नमः। प्रार्थना। अपराधशस्त्राणि क्रियन्तनीशं मया दाहोष्यमिति मामथवा समक्ष परमेश्वरी नमो देव्यै नमः। आह्वानं न जानामि न जानामि विसर्जनं पूजा चैवं न जानामि क्षम्यतां परमेश्वरी नमो देव्यै नमः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यपूजितं मया देवी परिपूर्णं तदस्तु मे नमो देव्यै नमः। अपराधसन्तं कृत्वा जगदम्बिते चोच्चरेत या गतिः सपवानोति न तां ब्रह्मदयाः सुराः नमो देव्यै नमः। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यच्छेसि तथा कुरु नमो देव्यै नमः। अज्ञानदृष्टमृत्ते भ्रान्त्यायनुमधिकं कृतं तत्त्वसर्वं क्षम्यतां देवी प्रसीद परमेश्वरी नमो देव्यै नमः। आवडमा कामेश्वरी जगन्माताः सच्चिदानन्दविग्रहे गृहाणाचार्मि मा प्रीत्या प्रसीद परमेश्वरी नमो देव्यै नमः। गृहाति गृह्य गोत्री त्वमं गृहणास्क समस्तकृतं जपं सिद्धि भवतु मे देवी तत्त्वप्रसादसुरेश्वरी नमो देव्यै नमः।